हरिः ओम्। सुप्रभातं, नमांसि। स्वस्ति सर्वेभ्यः। 2026तमे अब्दे मार्च् मासस्य 24 दिनाङ्कः, कलियुगाब्दः 128.5। श्रीपराभव नाम संवत्सरः, उत्तरायणं, वसन्तऋतुः, चैत्रः मासः, सौरमानरीत्या मीनमासस्य दशमं दिनं, शुक्लपक्षः, तिथिः षष्ठी, वासरः भौमवासरः, नक्षत्रं रोहिणी, योगः प्रीतिः, तदुपरि आयुष्मान्, करणं तैतिलः, तदुपरि गरजः। कालस्वरूपस्य भगवतो नारायणस्य परमानुग्रहेण सर्वेषाम् उद्दिष्टकार्यसिद्धिर्भवतु। सर्वेषाम् आयुरारोग्यसौख्यमस्तु। आरब्धकर्माणि शुभपर्यवसायिनी भवन्तु। सत्सङ्गप्राप्तिरस्तु। सर्वे देशसेवासन्नद्धाः, दीनानुकम्पायुक्ताः, दानशीलाः, धार्मिकाश्च सन्तु। शुभदिनम् इति गीर्वाणी।